यज्ञं वाहि वाहि यज्ञं वाहि यज्ञपतिं वाहि यज्ञं वाहि यज्ञपतिं वाहि यज्ञपतिं वाहि वाहि यज्ञपतिं वाहि वाहि यज्ञपतिं वाहि वाहि यज्ञपतिं वाहि यज्ञपतिं वाहि वाहि यज्ञपतिं वाहि मां वाहि यज्ञपतिं वाहि मां यज्ञपतिमिति यज्ञपतिं वाहि मां वाहि मां यज्ञनियं मां वाहि मां यज्ञनियं मां यज्ञनियं यज्ञनियमिति यज्ञनियं श्रियमेवावरुन्धे श्रीदेवादे पुनर्निवेद्याः क्षेमो वैरास्त्रस्य सीतो वादः क्षेममेवावरुन्धे ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानतु संकल्पमानं प्रकल्पमानं पकल्पमानं उपयुक्तं श्रेयोसेय आयुः सम्भूतं भूतं चित्रकेतुप्रभानाभां